श्री गुरुभ्यो नमः। हरि ओम। अथ अथर्ववेदस्य शत्रुपराजयः सूक्तम्। ओम इंद्रो मंथन्तु मंथिता सकरः शूरः पुरंदरः यथाहनामसेना अमित्राणां सहस्रशः पतिरज्जूरुपध्मानि पतिं सेना कृणोत्वमुं घृतमग्निं परादृश्यामित्राहत्वहस्त्वा दधतां भयम् अमोनस्वत्थनिस्रूणीः खादामून् खादिराजिरम् ताजद्व्यङ्गायव भज्यन्तां हन्त्वेनान् बधको वधैः पुरुषानमून् परुषाह्वः कृणोतु हन्त्वोनान् बधको वधैः क्षिप्रं सरैव भज्यन्तां बृहज्जालेन संदीताः अन्तरिक्ष्यं जालमासीज्जालदण्डादस्दिशो महीः तेनाभिधाय दस्यूना शक्रस्येनामपावपत् बृहद्भिजालं बृहतः शक्रस्य वाजिनीवतः तेन शत्रूनभिसर्वान्युज्यत यथा न मुच्यते कथमश्चनेषाम् बृहत्ते जालं बृहत इन्द्रशूरसहस्रार्घ्यस्य शतवीर्यस्य तेन शतं सहस्रमयुतं न्यर्बुदं जघाना शक्रोदस्यूनामभिधाय सेनया अयं लोको जालमासि चक्रस्य महतो महान् तेनाहमिन्द्रजालेनामूस्तमूसाभिदधामि सर्वान् सेदिरुग्रावृद्धिरात्रिश्चानपवाचना श्रमस्तदिन्द्रस्मोहश्च तैरमूनभिदधामि सर्वान् मृत्यवेमून् प्रयच्छामि मृत्युपाशैरमीशिताः मृत्युर्ये आघला दूतास्तेभ्य एनान् प्रति नयामि वड्वा नयतामून् मृत्युदूताय मदूता अपोम्भत परसहस्रा हन्यन्ता तृणेङ्गेनामत्यं भवस्या साध्यायेकं जालदण्डमुद्यत्य यन्त्योजसा रुद्रायेकं वसव एकमादित्यैरेक उद्यातः विश्वे देवा उपरिष्टा दुग्जन्तो यन्तोजसा मध्ये नघ्नन्तो यन्तु सेनामङ्गीरसो महीं वनस्पतीन् वानस्पत्यानोषधीरुतविरुधाः द्विपाच्चतुष्पादिष्णाभि यथा सेनाममूं हनान् गन्धर्वाप्सरसप्सर्वान् देवान् पुण्यजनान् पितॄन् दृष्टा न दृष्टा निश्नामि यथा सेनाममुं हनान् इमा उक्ता मृत्युपाशायेनाक्रन्यनमुच्यसे
अमुष्या हन्तु सेनाया इदं कूटं सहस्रशः घर्मः समिद्धो अग्निनायं होमः सहस्रशः भवश्च वृष्णीबाहुश्च सर्वसेनाममूहतम् मृत्योरासमापद्यन्ताक्षुदं सेदिं वधं भयम् इन्द्रश्चाक्षुजालाभ्यां सर्वसेनाममं हतम् पराजिता प्रत्रसता मित्रानुत्ताधावत ब्रह्मणा बृहस्पतिमनुत्तानां मामेषामोचिकश्चन अवापद्यन्तामेषामायुधारिमासकन् प्रदिधा विशुम् अथैषां बहुं बिभ्यतामेषावो घ्नन्तु मर्माणि सङ्क्रोशतामेनान्द्या वा पृथिवीशवन्तरिक्ष्यं सह देवताभिः मा ज्ञातरं मा प्रतिष्ठां वेदन्तमिथो विज्ञाना उपायन्तु यज्ञमृत्युम् दिशस्तस्तदस्रो स्वभतर्यो देवरथस्य पुरोडासा सफा अन्तरिक्ष्यमुद्भिः द्यावा पृथिवी पक्ष्यासि ऋतवोऽभिषावोऽन्तर्देशाः किङ्करावाक् परिरथ्यम् संवत्सरो रथा परिवत्सरो रथोपस्थो विराडीशाग्नि रथमुखम् संवत्सरो रथः परिवत्सरो रथोपस्थो विराडीशाग्निं रथमुखम् इन्द्रः सव्यष्ठानश्चन्द्रमाः सारथिः इतो जायेतो विजाय संजाय जय स्वाहा इमे जायन्तु परमे जायन्ता स्वाहेभ्यो दुराहामिभ्यः नीललोहितेनेनामूनव्यता वातमो नमी हरिः ओम्।